ओं नमो वेंकटेशाय। आध्यात्मिक विशेषाणां कृते स्वागतम्। आदौ प्रधानांशाः। तिरुमल क्षेत्रे भक्तजनानां महान् सम्मर्दः। भक्तजन सौकर्यार्थं देवस्थान पक्षतः सर्वव्यवस्थाः। देवस्थानस्य परियोजनानां परस्पर सहकारेण हिंदू धर्म प्रचारः। विविध विभागानां समन्वय समावेशे टीटीडी ईओ डॉक्टर सांबशिवराव वर्यस्य निर्णयः। महाराष्ट्रस्य विविध स्थानेषु श्रीनिवास कल्याणोत्सवः। टीटीडी अध्यक्षाय कृष्णमूर्तिवर्याय विशेष स्वागतम्। तिरुमल क्षेत्रे भक्तजनानां महान् सम्मर्दः दृश्यते। भगवतः दर्शनार्थं विविध स्थानेभ्यः लक्षशः भक्ताः तिरुमल क्षेत्रं प्रति समागताः वर्तन्ते। तिरुमल क्षेत्रस्य सोपानमार्गेषु सर्वत्र भक्तानां दर्शनं भवति। भक्तानाम् आगमनम् अनुसृत्य तिरुमल तिरुपति देवस्थानद्वारा सुलभदर्शनस्य तथा आवासस्य च व्यवस्था परिकल्पिता वर्तते। तिरुमल क्षेत्रे सर्वत्र भक्तानां महान् सम्मर्दः दृश्यते। तमिळ संप्रदायस्य पेरटासी मासं पुरस्कृत्य अधिकसंख्याकाः भक्ताः अत्र समागताः वर्तन्ते। तथैव विरामदिवसान् दृष्ट्वापि विविधस्थानेभ्यः भक्ताः अत्र समागताः सन्ति। शनिवासरे प्रातःकाले अलिपिरि सोपानमार्गे तथैव श्रीनिवासमंगापुर समीपात् विद्यमाने सोपानमार्गे च अधिकसंख्याकाः भक्ताः दृष्टाः। तिरुमल तिरुपति देवस्थानस्य विविध अधिकारिणः भक्तानां सौकर्य परिकल्पने निमग्नाः वर्तन्ते। देवस्थानस्य कार्यनिर्वहणाधिकारी डॉक्टर सांबशिवराव वर्यस्य आदेशानुसारम् अधिकारिणः तत्र सर्वविध व्यवस्थां कुर्वन्तः वर्तन्ते। भक्तेभ्यः आवासार्थं तथैव भोजनार्थं सर्वविध व्यवस्थाः सुष्ठु परिकल्पिताः। तिरुमल क्षेत्रस्य नारायणगिरि उद्यानवन पर्यन्तमपि भक्तानां पङ्क्तिः दृश्यते। अन्नप्रसाद विभागस्य सेवकाः आगतेभ्यः भक्तेभ्यः आदरपूर्वकम् अन्नदान वितरणं कुर्वन्तः वर्तन्ते। तिरुमल क्षेत्रे सर्वत्र गोविन्दनाम स्मरणं प्रतिध्वनितं भवति। तिरुपतिस्थ अलिपिरि बालाजी बस् निस्थानक समीपे पादमण्डप समीपे कपिलतीर्थे च अधिकसंख्याकाः भक्ताः वर्तन्ते। నరులెల్ల వానలలోనని వత్తురు కదలి నానాదిక్కుల నరులెల్ల వానలలోనని వత్తురు కదలి గోవింద హరి గోవింద। तमिळ संप्रदायस्य पेरटासी मासं पुरस्कृत्य तत्रापि तृतीय शनिवासर संदर्भे अत्यधिक संख्याकाः भक्ताः समागत्य पादमण्डप समीपे विशेष पूजादिकं निर्वहन् दीपादिकं च ज्वालितवन्तः। శతసహస్ర యోజన వాసులు సువ్రతములతోడని భక్తులు కదలి శతసహస్ర యోజన। पादमण्डपस्य समीपे विद्यमाने श्री वेंकटेश्वर स्वामिनः मन्दिरे भगवतः दर्शनं प्राप्य भगवतः पादुकाः शिरसि धृत्वा आलयस्य प्रदक्षिणम् अकुर्वन्। నానాదిక్కుల నరులెల్ల వానలలోనని భక్తులు కదలి గోవింద హరి గోవింద గోవింద హరి గోవింద గోవింద హరి గోవింద గోవింద హరి గోవింద। महाराष्ट्र राज्यस्य विविध स्थानेषु तिरुमल तिरुपति देवस्थान पक्षतः भगवतः कल्याणोत्सवाः आयोजिताः वर्तन्ते। महाराष्ट्र राज्यस्य बुल्दाना प्रान्ते भगवतः कल्याणोत्सवः महता वैभवेन सम्प्रवृत्तः। अस्मिन् कार्यक्रमे तिरुमल तिरुपति देवस्थानस्य अध्यक्षः डॉक्टर चदलवाड कृष्णमूर्तिवर्यः उपस्थितः आसीत्। अस्मै बुल्दाना जनाः विशेषतया स्वागतं व्याहृतवन्तः।
विविधवाद्यपुरस्सरं भगवतः आह्वानकार्यक्रमम् अस्मिन् सन्दर्भे अकुर्वन्। अत्रत्य कल्याणोत्सवविषये डाक्टर् चदलवाड कृष्णमूर्तिवर्यः स्वसन्तोषं प्राकटयतु। भगवतः वैभवस्य व्यापनार्थमेव तिरुमलतिरुपतिदेवस्थानद्वारा विशेषप्रयासः क्रियता इत्यवोचतु। तथैव अस्य मासस्य 4 दिनाङ्के नान्देड् समीपे भगवतः कल्याणोत्सवः महता वैभवेन प्रचलिष्यति इत्यपि अवोचतु। हिन्दूधर्मस्य प्रचारार्थं सर्वविध अवकाशाः समर्थतया विनियोक्तव्याः इति तिरुमलतिरुपतिदेवस्थानस्य श्रीकार्यनिर्वहणाधिकारी डाक्टर् डी सांबशिवराव वर्यः अवोचतु। तिरुपतिस्थ परिपालना भवने ईओ कार्यालये शनिवासरे विविध अधिकारिभिः सह समन्वय कार्यक्रमः सम्पन्नः। नवरात्र ब्रह्मोत्सवस्य प्रत्यक्ष व्याख्यानादिकं सुप्रसिद्ध पंडिताः कुर्वन्ति इति तिरुमलतिरुपतिदेवस्थानस्य श्रीकार्यनिर्वहणाधिकारी डाक्टर् डी सांबशिवराव वर्यः अवोचतु। 6 भाषासु प्रकाश्यमान तिरुमलतिरुपतिदेवस्थानस्य सप्तगिरिमासपत्रिका इतः परं वर्णरञ्जिता भविष्यति। अस्यां मासपत्रिकायां विविध प्रमुख कार्यक्रमाणां विवरणमपि इतः परं भवतु इत्यवोचतु। तिरुमलक्षेत्रं प्रति ये विशिष्टव्यक्तयः भगवतः दर्शनार्थं समागच्छन्ति तेषां पक्षतः अपि धर्मप्रचारस्य विविधव्यवस्थाः भवतु इत्यवोचतु। श्रीवेङ्कटेश्वर भक्तिवाहिनी निमित्तं तथैव FM रेडियो सप्तगिरि मासपत्रिका निमित्तमपि ते विशेषतया सन्दर्शनादिकं दद्युः इत्यवोचतु। विविध राज्यानां सुप्रसिद्ध पंडितानां कार्यक्रमाः श्रीवेङ्कटेश्वर भक्तिवाहिनी द्वारा प्रसारिताः भवेयुः इति अस्मिन् सन्दर्भे सूचनाम् अकरोत्। अस्मिन् समन्वय समावेशे तिरुमलतिरुपतिदेवस्थानस्य परियोजनानां विशेषाधिकारी श्री एन् मुक्तेश्वरराव वर्यः, श्रीवेङ्कटेश्वर भक्तिवाहिन्याः मुख्यकार्यनिर्वहणाधिकारी श्री AV नरसिंहराव, TTD PRO श्री T रवि, धर्मप्रचार परिषदः कार्यदर्शी श्री प्रयाग रामकृष्णः, TTD प्रेस् डेप्यूटी EO श्रीमती गौतमी, TTD प्राजेक्ट डेप्यूटी EO श्रीमती शारदा, सप्तगिरि मासपत्रिकायाः प्रधान संपादकः श्री शैलकुमारः, एडिटर श्री राधारमणः, आल्वार दिव्य प्रबंध परियोजनायाः विशेषाधिकारी श्री चोक्कलिंगम प्रभृतयः उपस्थिताः आसन्। तिरुपतिस्थे श्री कोदण्डरामालये श्रीरामस्वामिनः तिरुच्चिवाहन सेवा शनिवासरे सायंकाले प्रवृत्ता। सीतालक्ष्मण सहितं श्रीरामचन्द्रं रमणीयतया अलङ्कृत्य पुरवीथिकासु विहारम् अकारयन्। विविधस्थानेषु भगवतः स्वागतं व्याहृत्य मङ्गलनीराजनानि भक्ताः निवेदितवन्तः। श्रीकाळहस्तीश्वर क्षेत्रस्य वैभवव्यापनार्थं श्रीकाळहस्तीदेवस्थानद्वारा धर्मप्रचाररथयात्रा अनन्तपुरजनपदस्य विविधस्थानेषु क्रियमाणा वर्तते। श्रीकाशीविश्वेश्वर कोदण्डरामालयस्य समीपे श्रीकाळहस्तीश्वरस्य रथं संस्थाप्य पूजादिकं निर्वर्तितवन्तः। अस्मिन् सन्दर्भे काळहस्तीश्वरस्य दिव्यदर्शनं प्राप्तवन्तः। श्रीविनायकस्य सुब्रह्मण्यस्वामिनश्च दर्शनं प्राप्य भक्ताः कृतकृत्याः अभवन्। तमिळ्नाडुराज्यस्य काञ्चीपुरक्षेत्रे विद्यमाने श्रीवरदराजस्वामिनः आलये देव्याः उत्सवकार्यक्रमः सम्पन्नः। अस्मिन् सन्दर्भे अर्चकाः देवीं देवञ्च विशेषतया अलङ्कृत्य पूजितवन्तः। ततः परं रमणीयतया डोलोत्सवं निर्वर्तितवन्तः। अस्मिन् कार्यक्रमे भक्ताः आसक्त्या भागं गृहीतवन्तः। ततः परम् आन्दोलिका सेवा प्रवृत्ता। कस्मिंश्चित् सालवृक्षे श्रीभक्ताञ्जनेयः भक्तान् अनुगृह्णाति। आन्ध्रप्रदेशस्य पश्चिमगोदावरी जनपदस्य जंगारेड्डीगूडें समीपे विद्यमाने गुरुवायुगूडें प्रान्ते आञ्जनेयः रमणीयतया भक्तान् अनुगृह्णाति। अस्य आलयस्य विषये श्रीवेङ्कटेश्वर भक्तिवाहिनी पक्षतः कश्चन परिचयः। इदं पुण्यक्षेत्रं पश्चिमगोदावरी जनपदस्य जंगारेड्डीगूडें मण्डलस्य गुरुवायुगूडप्रान्ते विद्यते। सुविशाल प्राङ्गणयुक्ते अस्मिन् देवालये आञ्जनेयः भक्तान् अनुगृह्णाति। प्रायः 5 दशाब्देभ्यः पूर्वम् अरण्यप्रान्ते एकस्मिन् सालवृक्षे आञ्जनेयस्य साक्षात्कारः अभवत्। अस्मिन्नेव प्रान्ते श्रीभक्ताञ्जनेयस्य आलयनिर्माणकार्यक्रमः ततः परं प्रवृत्तः। सालवृक्षे आविर्भूतम् आञ्जनेयस्वामिनं प्रादेशिकाः मध्यमानो भक्ताञ्जनेयस्वामी इति आह्वयन्ति। आलयस्य उन्नतं शिखरं सर्वान् स्वागतीकरोति। अस्य गोपुरस्य उपरि विविध कलाकृतयः वर्तन्ते। आलयस्य प्राङ्गणे रमणीयध्वजस्तम्भः, परिवारदेवतानां च दिव्यदर्शनं वयं प्राप्तुं शक्नुमः। विशेषपर्वदिनेषु अत्र विशेषकार्यक्रमाः प्रवर्तन्ते। कृष्णा खम्मं गोदावरी जनपदेभ्यः नित्यं शतशः भक्ताः आगत्य भगवतः दर्शनं प्राप्नुवन्ति।
ध्वजस्तम्भसमीपे दीपान् ज्वालयित्वा प्रदक्षिणं निर्वहन्ति। तीर्णसङ्कल्पाः भक्ताः आलयं समागत्य अत्र केशखण्डनादिकार्यक्रमं निर्वहन्ति। अधिकसंख्याकाः भक्ताः अत्र भगवतः दर्शनं यथा प्राप्नुयुः तथा देवस्थानपक्षतः रमणीयतया व्यवस्थाः परिकल्पिताः वर्तन्ते। प्रसादवितरणादिव्यवस्था अपि सुष्ठु अत्र वर्तन्ते। अस्य भक्ताञ्जनेयस्य दिव्यदर्शनं सर्वे प्राप्नुयुः इति वयम् आशास्महे। तमिळ्नाडुराज्यस्य तिरुवारूर् जनपदस्य कुडुवासल प्रान्ते विद्यमाने श्री कनकवल्ली सहित कैलासनाथ देवालये अष्टबन्धनमहाकुम्भाभिषेककार्यक्रमः प्रवृत्तः। अस्मिन् सन्दर्भे गोमातुः पूजां निर्वर्त्य अश्वपूजाम् अपि निर्वहन्। तथैव होमादिकार्यक्रमाः पूर्णाहुत्या सुसम्पन्नाः। ततः परं पवित्रकलशजलेन आलयगोपुरस्य अभिषेकं निर्वहन्। तथैव परिवारदेवतानाम् अपि अभिषेकादिकार्यक्रमाः सम्प्रवृत्ताः। चित्तूरुनगरस्य विविधालयेषु विशेषकार्यक्रमाः प्रवृत्ताः। तमिळसम्प्रदायस्य पेरट्टासिमासं पुरस्कृत्य तत्रापि तृतीयशनिवासरसन्दर्भे गिरिंपेटप्रान्तस्य श्रीवेङ्कटेश्वरस्वामिनः आलये, नीवानदीतीरे विद्यमाने श्रीमहालक्ष्मी सहित श्रीवेङ्कटेश्वरालये, सन्तपेटाप्रान्ते विद्यमाने श्रीवरसिद्धिविनायकस्वामिनः देवालये च विशेषपूजादिकं निर्वहन्। अस्मिन् सन्दर्भे अभिषेककार्यक्रमाः, तुलसीपूजादिकार्यक्रमाः निर्वर्तिताः। विविधस्थानेभ्यः समागताः भक्ताः दीपज्वालनेन भगवतः दिव्यदर्शनम् अवाप्नुवन्। आदिपराशक्तिः विजयवाटिकायाः कृष्णानदीतीरे विद्यमाने इन्द्रकीलाद्रौ कनकदुर्गा देवी नाम्ना विराजते। अत्र देव्याः दिव्यक्षेत्रे महता वैभवेन शरन्नवरात्रोत्सवम् आचरन्ति। अस्य मासस्य 13 दिनाङ्कतः 22 दिनाङ्कपर्यन्तं महता वैभवेन उत्सवाः प्रचलन्ति। विविधस्थानेभ्यः सहस्रशः भक्ताः समायान्ति। आगतानां भक्तानाम् आवासार्थं भोजनार्थं च देवस्थानपक्षतः विविधव्यवस्थाः परिकल्प्यमानाः वर्तन्ते। तथैव क्षेत्रस्य अलङ्करणविषयेपि महती श्रद्धा प्रदर्शिता वर्तते। आन्ध्रप्रदेशस्य कर्नूलु जनपदस्य नन्द्यालनगरे विद्यमाने श्री नागलिङ्गेश्वरस्वामिनः आलये श्री लक्ष्मीमहागणपतेः विशेषपूजादिकं निर्वहन्। संकष्टहरचतुर्थीं पुरस्कृत्य पञ्चामृतेन अभिषिक्तवन्तः। भक्ताः भक्तिश्रद्धाभ्याम् उत्सवे भागमगृह्णन्। श्री लक्ष्मीमहागणपतेः श्री नागलिङ्गेश्वरस्य दिव्यदर्शनम् अस्मिन् सन्दर्भे अवाप्नुवन्। तमिळ्नाडुराज्यस्य श्रीरङ्गं श्रीमदाण्डवन् स्वामिपादाः काञ्चीपुरस्य वरदराजपेरुमाळ् आलयस्य सन्दर्शनम् अकुर्वन्। अस्मिन् सन्दर्भे आलयाधिकारिणः अर्चकाश्च स्वामिवर्येभ्यः पूर्णकुम्भस्वागतं व्याहरन्। अस्मिन् सन्दर्भे आण्डवन् स्वामिपादाः शिष्यवृन्देन सह वरदराजस्वामिनः दिव्यदर्शनम् अवाप्नुवन्। आध्यात्मिकविशेषाणां समाप्तेः पूर्वं पुनरेकवारं प्रधानांशाः। तिरुमलक्षेत्रे भक्तजनानां महान् सम्मर्दः। भक्तजनसौकर्यार्थं देवस्थानपक्षतः सर्वव्यवस्थाः। देवस्थानस्य परियोजनानां परस्परसहकारेण हिन्दूधर्मप्रचारः। विविधविभागानां समन्वयसमावेशे टीटीडी ईओ डॉ साम्बशिवराव वर्यस्य निर्णयः। महाराष्ट्रस्य विविधस्थानेषु श्रीनिवासकल्याणोत्सवाः। टीटीडी अध्यक्षाय कृष्णमूर्तिवर्याय विशेषस्वागतम्। आध्यात्मिकविशेषाः एतावता समाप्ताः। अद्य मध्याह्ने प्रसार्यमाणे तेलुगुभाषायाः आध्यात्मिकविशेषे पुनर्मिलामः। ओं नमो वेङ्कटेशाय।